श्रीमद् वाल्मीकिरामायणम् अयोध्याकाण्डम् अष्टसप्ततितमः सर्गः। अत यात्रां समीहन्तं शत्रुघ्नो लक्ष्मणानुजः भरतं शोतसन्तप्तम् इदं वचनमब्रवीत्। गतिर्यः सर्वभूतानां दुःखे किं पुनरात्मनः, स राम सन्त्वसम्पन्नः स्त्रिया प्रवाजिनाम् प्रव्राजितां वनम्। भलवान् वीर्यसम्पन्नो लक्ष्मणो नाम योऽप्यसौ किं न मोचयते रामं कृत्वापि पितृनिग्रहम्। पूर्वमेव तु निग्राह्यः समवेक्ष्य नयानयो उत्पथं स समारूढो नार्या राजा वनं गतः। इति सम्भाषमाणे तु शत्रुघ्ने लक्ष्मणानुजे प्राग्द्वारे भृत्तता कुब्जा सर्वाभरणभूषितां लिप्ता चन्दनसारेण राजवस्त्राणि बिभ्रति। विविधं विविधैस्तैस्तैर्भूषणैश्च विभूषिता मेखलादामभिश्चित्रैरन्यैश्च वरभूषणैः। बभासे बहुभिर्बद्धा रज्जुभिरिव वानरी तां समीक्ष्य तदा द्वास्थौ भृशं पापस्य कारिणीं गृहीत्वा करुणं कुब्जां शत्रुघ्नाय न्यवेदयत्। यस्याः कृते वने रामो न्यस्तदेहश्च वः पिदा सेयं पापानृशंसा च तस्याः कुरु यथा मति। शत्रुघ्नश्च तदा ज्ञाय वचनं वृषदुःखितः अन्तःपुरचरान् सर्वानित्युवाच धृतव्रतः। तीव्रमुत्पादितं दुःखं भ्रातॄणां मे तथा पितुः यथा सेयं नृशंसस्य कर्मणः फलमश्रुताम्। एवमुक्त्वाच्च तेनाशु सखी जनसमावृता गृहीता बलवत् कुब्जा सा तद्गुहमनादयत्। ततः सम्भृशसन्तप्तस्तस्याः सर्वसखी जनः। क्रुद्धमाज्ञाय शत्रुघ्नं व्यपलायत सर्वशः अमन्त्रयत कृत्स्नश्च तस्य सर्वसखी जनः। यथायं समुमक्रान्तो निःशेषं न करिष्यति आनुक्रोशां वदान्यां च धर्मज्ञां च यशस्विनीं। कौसल्यां शरणं यामः माहिनोऽग्निध्रुमा गतिः। सचरोषेण संवीतः शत्रुघ्नशत्रुशासनः सञ्च कर्म तदा कुब्जां क्रोशन्तीं पृथिवीनले। तस्यां ह्यकृप्यमानायामन्तरायां ततस्ततः चित्रं बहुविधं भाण्डं पृथिव्यां तद्वद्यशीयत। तेन भाण्डेन विस्तीर्णं श्रीमद्राजनिवेशनम् अशोभत तदा भूयः शारदं गगनं यथा। सबली बलवत् क्रोधात् गृहीत्वा पुरुषशभः कैकेयीम् अभिनिर्भत्स्य बभाषे परुषं वचः। तैर्वाक्यैः परुषैर्दुःखैः कैकेयी भृशदुःखिता शत्रुघ्नभयसन्त्रस्ता पुत्रं शरणमागता। तं प्रेक्ष्म भरतः क्रुद्धं शत्रुघ्नमिदमब्रवीत् अवध्या सर्वभृतानां प्रमदा क्षम्यतामिति हन्यामहमिमां
पापां कैकेयीं दृष्टचारिणीं यदि मां धार्मिको रामो नामृयेन् मातृधावक मातृधातकम् इमामपि हतां कुब्जां यदि जानाति राघवः त्वां च मां चैव धर्मात्मानाभिभाषिष्यते ध्रुवं भरतस्य वच श्रुत्वा शत्रुघ्नो लक्ष्मणानुजः न्यवर्तत ततो दोषात् तां मुमोच च मूर्छितां सापादमूले कैकेय्या मन्थरा निपपातः निःश्वसन्ती सुदुःखार्ता कृपणं विललापः शत्रुघ्नवीक्षेपमि विमूढसंयां समीक्ष्य कुब्जां भरतस्य माता शनैः समाश्वासय यदार्थरूपां क्रौञ्चीं विलघ्नामिव वीक्षमानाम् इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे अष्टसप्ततितमः सर्गः।